नमस्ते। नमस्ते नमस्ते। शारदे देवि। शारदे देवि। शारदे देवि। काश्मीरपुरवासिनि, one word. Kashmir. Kashmir Kashmir. पुरवासिनि। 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 काश्मीरपुरवासिनि। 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 त्वामहं। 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 प्रार्थये। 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 नित्यं। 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 विद्यां बुद्धिं। विद्यां बुद्धिं। विद्यां बुद्धिं। च देहि मे। च देहि मे। च देहि मे। Full line. ಇಲ್ಲಿ ಗಮನಿಸ್ಬೇಕು, ಶಾರದ ದೇವಿ ಹ್ರಸ್ವ, ಕಾಶ್ಮೀರ ಪುರವಾಸಿನಿ ನಿ ಹ್ರಸ್ವ, ದೇಹಿ ಹ್ರಸ್ವ. ಓಕೆ. Full line. ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರ ಪುರವಾಸಿನಿ. ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರಪುರವಾಸಿನಿ. ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರಪುರವಾಸಿನಿ. ತ್ವಾಮಹಂ ಪ್ರಾರ್ಥಯೇ ನಿತ್ಯಂ ವಿದ್ಯಾಂ ಬುದ್ಧಿಂ ಚ ದೇಹಿ ಮೇ. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे. ಫುಲ್ ಲೈನ್ ರಾಗ. ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರ ಪುರವಾಸಿನಿ. नमस्ते शारदे देवि काश्मीरपुरवासिनि. ಸಾರಿ. नमस्ते शारदे देवि काश्मीरपुरवासिनि. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे. ಫುಲ್ ಶ್ಲೋಕ. ನಮಸ್ತೆ ಶಾರದೆ ದೇವಿ ಕಾಶ್ಮೀರ ಪುರವಾಸಿನಿ ತ್ವಾಮಹಂ ಪ್ರಾರ್ಥಯೇ ನಿತ್ಯಂ ವಿದ್ಯಾಂ ಬುದ್ಧಿಂ ಚ ದೇಹಿ ಮೇ. नमस्ते शारदे देवि काश्मीरपुरवासिनि. त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे.